श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ सप्तमोऽध्यायः நான்காவது ஸ்கந்தம் ஏழாவது அத்தியாயம் தக்ஷனது வேள்வி நிறைவு பெறுதல். மைத்ரேய உவாச்ச இத்யஜேனானுநீதேன பவேன பரிதுஷ்யதா அப்யதாயி மகாபாஹோ பிரஹஸ்ய ஸ்ரூயதாமிதி. श्रीमहादेव उवाच नागं प्रजेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया. प्रजापतेर्दत्तशीर्ष्णो भवध्वजमुखं शिरः मित्रस्य चक्षुषेषेत भागं स्वं बर्हिषो भगः. पूषा तु यजमानस्य तद्भिर्जक्षतु पिष्टभुक् देवा प्रकृतसर्वाङ्गा हेम उच्चेशनं ददुः. बाहुभ्याम् अश्विनो पूष्णो हस्ताभ्यां कृतबाहवः भवन्त्वद्वर्यवश्चान्ये भस्तश्मश्रुभृगुर्भवेत्. मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीडुष्टमोदितं परितुष्टात्मभिस्तात साधु साद्वित्यताब्रुवन्. ततो मीड्वां समामन्त्र्य शुनासीरासहर्षिभिः भूयस्तत्तेव यजनं समीड्वद्वेधसो ययुः. विधाय कात्स्न्येन च तद्यदाह भगवान् भवः सन्ददुःखस्य कायेन सवनीयपशो शिरः. सन्दीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोत्तस्थौ ददृशे चाग्रतो मृढम्. तदा वृषध्वजत्वेष कलिलात्मा प्रजापतिः शिवावलोकात् अभवत् श्रद्रद्रतैवामलः. भवस्तवाय कृतदेर्नाशक्नोदनुरागतः औत्कण्ठ्याद्बाष्पकलया सम्परेतां सुतां स्मरन् कृच्छ्रात् संस्तभ्य च मनः प्रेमविह्वलितः सुधीः. शशंस निर्व्यलीकेन भावेनेशं प्रजापतिः. दक्ष उवाच भूयान् अनुग्रह अहो भवता कृतो मे दण्डस्त्वया मयि भृतो यदभिप्रलब्धः. न ब्रह्मबन्धुषु च वां भगवन् अवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु. विद्या तपोव्रतधरान्मुखतः स्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक्. तद्ब्राह्मणान् परमसर्वविपत्सु पासि पालः पशूनिव विभो प्रगृहीतदण्डः. योऽसौ मया विदिततत्त्वदृशा सभायां क्षिप्तो दुरुक्तिविशिखैरगणय्यतन्माम्. अर्वाक्पतन्तमर्हत्तम् अनिन्दयापात् दृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत्. मैत्रेय उवाच क्षमाप्यैवं समीड्वांसं ब्रह्मणा चानुमन्त्रितः कर्मसन्धानयामास सोपाध्यायर्द्विगादिभिः. वैष्णवं यज्ञसन्दत्यै त्रिकपालं द्विजोत्तमाः पुरोडाशं निरवपन् वीरसंसर्गशुद्धये. अध्वर्युना आतः विषा यजमानो विशाम्पते धिया विशुद्धया दद्यौ तथा भ्रातुरभूद्धरिः. तदा स्वप्रभया तेषां द्योतयन्त्या दिशो दश
मुष्णं स्तेज उपानीतस्ताक्ष्येन स्तोत्रवाजिना श्यामो हिरण्यरशनो अर्ककिरीटजुष्टो नीलालकभ्रमरमण्डितकण्डलास्यः कम्वब्जचक्रशरचापगदासि चर्म व्यग्रैर्हिरण्यमयभुजैरिव कर्णिकारः वक्षस्य देश्रुतवधूर्वनमाल्युदार हासावलोककलया रमयंश्च विश्वम् पार्श्वभ्रमद्व्यजनचामरराजहंसः श्वेताद्रपत्रशशिनो परिरज्यमानः तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुः सहसोत्थाय ब्रह्मेन्द्रत्रक्ष्यनायकाः तत्तेजसा हतरुचः सन्नजिह्वाससाध्वसाः मूर्ध्ना धृताञ्जलिपुटा उपतस्तुरदोक्षजम् अप्यर्वाग्वृत्तयो यस्य महित्वात्मभुवादयः यतामतिगृह्णन्ति स्म कृतानुग्रहविग्रहम् दक्षो गृहीतार्हणसाधनोत्तमं यज्ञेश्वरं विश्वसृजां परं गुरुं सुनन्दनन्दात्यनुकैर्वृतं मुधा गृणन् प्रपेदे प्रयतकृताञ्जलिः दक्ष उवाच शुद्धं स्वधाम्न्युपरता किल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायां तिष्ठं स्तयैव पुरुषत्वमुपेत्य तस्याम् आस्ते भवानपरिशुद्धैवात्मतन्त्रः ऋत्विज ऊचुः तत्त्वं न ते वयमनञ्जनरुद्रशापात् कर्मण्यवग्रहधियो भगवन् विधामः धर्मोपलक्षणमिदं त्रिवृदद्वराख्यम् ज्ञातं यदर्थमधिदैवमदो व्यवस्थाः सदस्याः ऊचुः उत्पद्यद्वन्यशरण उरुक्लेशतुर्गेन्दगोक्र प्यालान्विष्टे विषयं मृगदृश्यात्मगेहोरुभारः द्वन्द्वश्वभ्रे कलमृगभये शोकदावेज्ञसातः पादौ कस्ते शरणतगता याति कामोपसृष्टः रुद्र उवाच तव वरद वराङ्ग्रौ आशिषेहाखिलार्थे ह्यपि मुनिभिरसक्तैरादरेणार्हणीये यदि रचितधियं माविद्यलोकोपविद्धं जपति न गणये तत्त्वत्परानुग्रहेण भृगुरुवाच यन्मायया गहनयापहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः नात्मन् श्रितं तव विदन्त्यधुनाभितत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः ब्रह्मोवाच नैतत्स्वरूपं भवतोऽसौ पदार्थ भेदग्रहैः पुरुषो यावदीक्षेत् ज्ञानस्य चार्थस्य गुणस्य चाश्रयो मायामयाद्व्यतिरिक्तो यतस्त्वम् इन्द्र उवाच इदम् अभ्यच्युत विश्वभावनं वपुरानन्दकरं मनोदृशां सुरविद्वेक्षपनैरुदायुतैर्भुजदण्डैरुपपन्नमष्टभिः पन्त्यः ऊचुः यज्ञोऽयं तव यजनायकेन सृष्टो विध्वस्तौ पशुपतिनाद्यदक्षकोपात् तं नस्त्वं शवशयनाभशान्तमेदं यज्ञात्मन्नळिनरुचादृशा पुनीः
ऋषयः ऊचुः अनन्वितं ते भगवन् विचेष्टितं यदात्मना आचरसि हि कर्म नाज्यसे विभूतये यतौपसेदुरीश्वरीं न मन्यते स्वयमनुवर्ततीं भवान् सिद्धा ऊचुः अयं त्वत्कथामृष्टपीयूषनद्यां मनोवारणक्लेशदावाग्निदग्धः दशार्तो अवगाढो न सस्मारदावं न निष्क्रामति ब्रह्मसम्पन्नवन्नः यजमान्युवाच स्वागतं ते प्रसीदेश तुभ्यं नमः श्रीनिवास श्रियाकान्तयात्राहिनः त्वामृतेदीशनाङ्गैर्मखः शोभते शीर्षहीनः कपन्दो यथा पूरुषः लोकपाल ऊचुः दृष्टः किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन दृश्यं माया ह्येषा भवती याहि भूमन् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः योगेश्वरा ऊचुः प्रेयान्न तेऽन्योऽस्त्यमुतस्त्वयि प्रभो विश्वात्मनीक्षेण पृथक्य आत्मनः अतापि भक्त्ये शतयोपधावताम् अनन्यवृत्त्यानुगृहान वत्सलः जगत् उद्भवस्थितिलयेषु दैवतो बहुविद्यमानगुणयात्ममायया रचितात्मभेदमतये स्वसंस्थया विनिवर्तितभ्रमणगुणात्मने नमः ब्रह्मोवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च सूतये निर्गुणाय च यत्काष्ठां नाहं वेदापरेऽपि च अग्निरुवाच यत्तेजसाहं सुसमित्ततेजा हव्यं वहे स्वद्वर आज्यसिक्तं तं यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञं देवा ऊचुः पुरा कल्पापाये स्वकृतमुदरीकृत्य विकृतं त्वमेवाद्यस्तस्मिन् सलिल उरकेन्द्रादिशयने पुमान् शेषे सिद्धैर्हृदि विमृशितात्यात्मपदवीः स एवात्याक्ष्णोर्यपतिचरसि भृत्या नवसिनः गन्धर्वा ऊचुः अंशांशास्ते देवमरीच्यादय एते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगाः क्रीडाभाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नाथ नमस्ते करवाम विद्याधरा ऊचुः त्वन्माययार्थम् अभिबध्य कलेवरेऽस्मिन् कृत्वा ममाहमिति दुर्मतिरुत्पदैस्वैः क्षिप्तोऽप्यसद्विषयलालस आत्ममोहं युष्मत्कथामृतनिषेवक उद्युदस्येत् ब्राह्मणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रः समिद्धर्भपात्राणि च स्वं सदस्य द्विजोदम्बती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः त्वं पुरा गाम्रसाया महासूकरो तं श्रया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदन् लीलया योगिभिर्व्युज्जहर्त त्रयिगात्रयज्ञक्रतुः सप्रसीद त्वम् अस्माकम् आकाङ्क्षतां दर्शनं ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञेश ते
यज्ञविघ्नाक्षयं यान्ति तस्मै नमः। मैत्रेय उवाच इति दक्षः कविर्यज्ञं भद्ररुद्रावमर्षितं कीर्त्यमाने ऋषिकेशे सन्निन्ये यज्ञभावने। भगवान् स्वेन भागेन सर्वात्मा सर्वभागभोक् दक्षं बभाष आभाष्य प्रीयमानैवानग। श्रीभगवानुवाच अहं ब्रह्मा च सर्वश्च जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः। आत्ममायां समाविश्य सोऽहं गुणमयीं द्विजः सुजन् रक्षन् हरन् विश्वं दद्रे संज्ञां क्रियोचितां। तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेतेनाज्ञोऽनुपश्यति। यथा पुमान्न स्वाङ्गेषु शिरः पाण्यादिषु क्वचित् पारक्यबुद्धिं कुरुते एवं भूतेषु मत्परः। त्रयाणामेकभावानां यो न पश्यति वैभिदां सर्वभूतात्मनां ब्रह्मन् स शान्तिमधिगच्छति। मैत्रेय उवाच एवं भगवता तिष्ठः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवानुभयतो यजत्। रुद्रं च स्वेन भागेन ह्युपधावत्समाहितः कर्मणोदवसानेन सोमपानितरानपि उदवस्य सहद्विग्भिः सस्नौ अवभृतं ततः। तस्माऽप्यनुभावेन स्वेनैवावाप्तराधसे धर्म एव मतिं धत्वा त्रिदशास्ते दिवं ययुः। एवं दाक्षायणी हित्वा सती पूर्वकलेवरम् जज्ञे हिमवतक्षेत्रे मेनायामिति शुश्रुम। तमेव दयितं भूय आवृङ्क्ते पतिमम्बिका अनन्यभावैकगतिं शक्तिः सुप्तेव पूरुषम्। एतद्भगवतः शम्भोः कर्मदक्षाद्वरदृहः श्रुतं भागवदशिष्याद् उद्धवान् मे बृहस्पतेः। इदं पवित्रं परमीशचेष्टितं यशस्यमायुष्यमगौगमर्षणं यो नित्यधा कर्ण्यनरोऽनुकीर्तयेत् धुनोत्यघं कौरवभक्तिभावतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञ सन्दानन्नाम सप्तमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।